लक्ष्मी दिव्य
गजेन्द्रे मणिगस्त्राब्देहं कुम्भनित्यं सात्वस्तां सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षेत्रसमुद्रां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनतां लोकैकदीपाङ्करां श्रीमन्मन्दकटाक्षब्दविभवत्पुण्येन्द्रङ्गाधरां स्वां त्रैलोक्यकुटुम्बिनीं सरसावन्द्यं सिद्धलक्ष्मीं मोक्षलक्ष्मीं वरलक्ष्मीं जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्नमं सर्वदा वरां सौभास्मीतिपुत्राङ्क्रैर्वहन्तीं कमलास्तस्तां बालार्कोटिप्रतिमात्रनेत्रामजीवं मान्यगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी सुप्रणो देवी सरस्वती वाजयविवाचनीवते दीनां विच्यवति गौरीं या शरणानि चक्षुपदे द्विपदी सा चतुष्पदी अष्टापदी नवपदी बुभूषि काली समकाल आत्मप्रदक्षिण नमस्कारं समर्पयामि यानि कानि च पापानि जन्मानि च पुराख्यातानि तानि प्रदक्षिणं पदेवदे पापोऽहं पापं कालभैरव आत्मप्रदक्षिण नमस्कारं समर्पयामि हरिः ओम् देवराज सेव्यमान पावनाङ्घ्रि पंकजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाद्वितारकं परं नीलकण्ठमोक्षदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे शूलङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामय भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे भक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं चितं समस्तलोकविग्रहं निक्वनिन्मनोज्ञहेमकिङ्किनीलसत्कटिं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे धर्मसेतुपालकं स्वधर्ममार्गनाशकं कर्मपापमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताण्डमण्डलं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्मतीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणकरालग्रन्थमोक्षणं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे मट्टासभिन्नपद्मजाण्डकोशसन्ततिं दुष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथकालभैरवं भजे काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्तुतिं काशिकापुरादिनाथकालभैरवं भजे कालपुरादिनाथकालभैरवं भजे कालभैरवाष्टकं पतन्ते मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाकृसन्निधं ध्रुवं ते प्रयान्ति कालभैरवाकृसन्निधं ध्रुवं काशिकापुरादिनाथकालभैरवं भजे कालभैरवं भजे कालभैरवं भजे इति शंकराचार्य विरचितं कालभैरवाष्टक संपूर्णं ओं काल
వచ్చిందా ఓకేనా ఆయుర్వేద వైద్యనాథ వాళ్ళు అది తీసుకుంటుంది నేను కూడా అది బాగున్నాయా గురుస్వామి బాగుందా స్వామి హెల్త్ బాగాలేదండి బాగుందా ఉన్నా సార్ 90